कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। प्रजवं वै प्रजवमिति प्रजवम् एतेन यन्ति यत् यद्दशमम् दशममहः अहः पापावहीयम् वै पापावहीयमिति पापावहीयम् एतेन भवन्ति यत् यद्दशमम् दशममहः अहर्यः यो वै प्रजवम् यता प्रजवमिति प्रजवम् यतामपथेन प्रतिपद्यते यः प्रतिपद्यत इति प्रतिपद्यते यस्थानगुं हन्ति यः यो भ्रेषण्येति सः नीयेति स हीयते सः स यः यो वै दशमे अविवाक्य उपहन्यते अविवाक्य इत्यविवाक्ये उपहन्यते सः उपहन्यत इत्युपहन्यते स हीयते तस्मै यः य उपहताय उपहतायेत्युपहताय व्याहतम् व्याहेति आह तमेव अन्वारभ्येत्यनो आरभ्य समश्नुते अथ यः यो व्याहसः व्याहेति आह स हीयते तस्मात् दशमे अविवाक्य उपहताय अविवाक्य इत्यविवाक्ये उपहताय न उपहतायेत्युपहताय न व्युच्यमथो युच्यमिति उच्यम् अथो इत्यथो खल्वाहुः आहुर्यज्ञस्य वै समृद्धेन देवाः समृद्धेनेति समृद्धेन देवाः सुवर्गम् सुवर्गमिति सुभागम् लोकमायन् यज्ञस्य व्यर्थेनासुरान् व्यर्थेनेति विरुद्धेन असुरान् पराभावयन् अभावयन्निति यत् खलु वै यज्ञस्य समृद्धम् तत् समृद्धमिति समृद्धम् तद्यजमानस्य यद्व्यर्थम् तत् व्यर्थमिति विरुद्धम् तद्भ्रातृव्यस्य स यः यो वै दशमे अविवाक्य उपहन्यते अविवाक्य इत्यविवाक्ये उपहन्यते सः उपहन्यत इत्युपहन्यते स एवाति अतिरेचयति ते ये
ये बाह्याः बाह्यादृशीकवः दृशीकवः स्युः स्युस्ते तेभि विभ्रूयुः ब्रूयुर्यदि यदि तत्र न विन्देयुः विन्देयुरन्तः सदसात् अन्तः सदसाद्युच्यम् अन्तः सदसादित्यन्तः सदसात् युच्यम् यदि युच्यमिति उच्यम् यदि तत्र न विन्देयुः विन्देयुर्गृहपतिना गृहपतिना व्युच्यम् गृहपतिनेति गृहपतिना युच्यम् तत् युच्यमिति उच्यम् तद्युच्यम् युच्यमेव युच्यमिति उच्यम् एवाथ वै वा एतत् सर्पराज्ञिया सर्पराज्ञिया ऋग्भिः सर्पराज्ञिया इति सर्पराज्ञिया ऋग्भिः स्तुवन्ति ऋग्भिरितृकेभिः स्तुवन्तीयम् इयम् वै सर्पतः सर्पतो राज्ञी यद्वै वा अस्याम् किम् चार्चन्ति यत् यदानृचुः आनृचुस्तेन तेनेयम् इयम् सर्पराज्ञी ते सर्पराज्ञीति सर्पराज्ञी ते यदेव किम् वाचा नृजुः आनृचुर्यत् यदतोधि अतोऽध्यर्चितारः अर्चितारस्तत् तदुभयम् उभयमाप्त्वा अवरुध्येत्यवरुध्य उत्तिष्ठाम तिष्ठामेति इति ताभिर्मनसा स्तुवते न वै वा इमामश्वरथः अश्वरथो न अश्वरथ इत्यश्वरथः नाश्वतरीरथः अश्वतरीरथः सद्यः अश्वतरीरथ इत्यश्वतरीरथः सद्यः पर्याप्तुमर्हति पर्याप्तुमिति पर्याप्तुम् हरिहरिमनः मनो वै वा इमागुं सद्यः पर्याप्तुमर्हति पर्याप्तुमिति पर्याप्तुम् हरिहरिमनः परिभवितुमथ परिभवितुमिति परिभवितुम् अथ ब्रह्म वदन्ति परिमिताः परिमिता वै परिमिता इति परिमिताः वारिचः ऋचः परिमितानि सामानि परिमितानीति परिमितानि सामानि परिमितानि जुजुगुंषि परिमितानीति परिमितानि जुजुगुष्यथ अथैतस्य एतस्यैव एवान्तः अन्धो नास्ति अस्ति यद्ब्रह्म तत्प्रतिगृह्णते प्रतिगृणत इति प्रतिगृह्णते अचक्षीत चक्षीत स प्रतिगर इति प्रतिगरः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति किं द्वादशाहस्य प्रथमेन द्वादशाहस्येति द्वादशाहस्य प्रथमेनाह्ना ऋत्विजान् यजमानो वृन्द इति तेजः तेज इन्द्रियमिति किं विधीयेनेति इति प्राणान्
प्राणानन्नाद्यम् प्राणानिति प्राणान् अन्नाद्यमिति अन्नाद्यमित्यन्नाद्यम् इति किम् तृतीयेन तृतीयेनेति इति त्रीनिमान् इमान् लोकानिति इति किम् चतुर्थेनेति इति चतुष्पदः पशून् चतुष्पद इति चतुःपदः पशूनिति इति किम् पञ्चमेनेति इति पञ्चाक्षराम् पञ्चाक्षरामिति पञ्चाक्षराम् पङ्क्तिमिति इति किम् षष्ठेनेति इति षड्ऋतूनिति इति किम् सप्तमेनेति इति सप्तपदाम् षट्वरीम् सप्तपदामिति सप्तपदाम् षट्वरीमिति इति किमष्टमेनेति इति अष्टाक्षराम् गायत्रीम् अष्टाक्षरामित्यष्टाक्षराम् गायत्रीमिति इति किम् नवमेनेति इति त्रिवृतम् त्रिवृतमिति त्रिवृतम् स्तोममिति इति किम् दशमेनेति इति दशाक्षराम् विराजम् दशाक्षरामिति दशाक्षराः विराजमिति विराजम् इति किमेकादशेनेति एकादशाक्षराम् त्रिष्टुभम् एकादशाक्षरामित्येकादश अक्षराः त्रिष्टुभमिति इति किम् द्वादशेनेति इति द्वादशाक्षराम् द्वादशाक्षरामिति द्वादश अक्षराः जगतीमिति एतावद्वै वा अस्ति यावदेतद्यावदेव एवास्ति तदेषाम् वृन्ते इति वृन्ते एष वै आप्तो द्वादशाहो द्वादशाः त्रयोदशरात्रः समानम् त्रयोदशरात्र इति त्रयोदशरात्रः समानम् हि
छिन्द्यर्यते यन्मध्ये मध्ये अधिरात्रम् कुर्युः अधिरात्रमित्यतिरात्रम् कुर्युरुपदासुका उपदासुका गृहपतेः उपदासुकेत्युपदासुका गृहपते वाग् गृहपतेरिति गृहपतेः वाक् स्यात् स्यादुपरिष्टात् उपरिष्टात् छन्दोमानाः छन्दोमानाः महाव्रतम् छन्दोमानामिति छन्दः मानाः महाव्रतम् कुर्वन्ति महाव्रतमिति महाव्रतम् कुर्वन्ति सन्तताम् सन्ततामेव सन्ततामिति सन्तताम् एव वाचम् वाचमव अवरुन्धते रुन्धते नपदासुका अनपदासुका गृहपतेः अनपदासुकेत्यनपदासुका गृहपतेर्वाक् गृहपतेरिति गृहपतेः वाक् भवति भवति प्रशमः अशमो वै वै छन्दोमाः छन्दोमा अन्नम् छन्दोमा इति छन्दः माः अन्नम् महाव्रतम् महाव्रतं यद् महाव्रतमिति महाव्रतं यदुपरिष्टात् उपरिष्टात् छन्दोमानाः छन्दोमानाः महाव्रतं छन्दोमानामिति छन्दः मानाः महाव्रतं कुर्वन्ति महाव्रतमिति महाव्रतं कुर्वन्ति पशुषु पशुषु चैव देवान्नाद्ये अन्नाद्ये च अन्नाद्येत्यन्नाद्ये च प्रतिष्ठन्ति तिष्ठन्ति तिष्ठन्ति आदित्या अकामयन्त अकामयन्तोभयोः उभयोः लोकयोः ऋत्वयाम ऋत्वयामेति इति ते तथेदम् एतम् चतुर्दशरात्रमपश्यन् चतुर्दशरात्रमिति चतुर्दशरात्रम् अपश्यन् आहरन् अहरन् तेनायजन्त यजन्त ततः ततो वै ते उभयोः लोकयोराध्रुवन् अस्मिन्निश्च चामुष्मिन् अमुष्मिन्निश्च छये एवं चतुर्दशरात्रमासते चतुर्दशरात्रमिति चतुर्दशरात्रम् आसत उभयोरेव लोकयोः ऋध्रुवन्ति अस्मिन्निश्च चामुष्मिन् अमुष्मिन्निश्च चतुर्दशरात्रो भवति चतुर्दशरात्र इति चतुर्दशरात्रः भवति सप्तग्राम्याः ग्राम्या ओषधयः सप्तारण्याः आरण्या अवरुध्यैः यत्पराचीनानि पृष्ठानि भवन्ति अमुमेव तैर्लोकमभिजयन्ति जयन्ति यत्प्रतीचीनानि पृष्ठानि भवन्ति इममेव तैर्लोकमभिजयन्ति जयन्ति त्रयस्त्रिपुंसौ मध्यतः त्रयस्त्रिपुंसामिति त्रयः त्रिपुंसौ मध्यतस्तोमौ भवतः साम्राज्यमेव साम्राज्यमिति साम्राज्यम् एव गच्छन्ति अधिराजौ भवतः अधिराजामित्यधिराजौ भवतोऽधिराजाः अधिराजा एव अधिराजा इत्यधिराजाः एव समानानां भवन्ति अधिरात्रामभितः अधिरात्रामित्यधिरात्रो अभितो भवतः परिगृहीत्यै इति परिगृहीत्यै प्रजापतिः सुवर्ग
स्वर्गं प्रजापतिरिति प्रजापतिः स्वर्गं लोकं स्वर्गमिति सुभागं लोकमैः ऐतं तं देवाः देवानो नन्वाहिन्ये आयन्ताने आदित्याः आदित्याश्च च पशवः पशवश्च जानो अन्वाहिन्ये आयन्ते ते देवाः देवा अभ्रुवन् अभ्रुवनयाने यां पशून् पशूनुपाजीविष्म उपाजीविष्मते उपाजीविष्मेत्युप अजीविष्म तरिमे इमेऽन्वाग्वन्ने अन्वाग्वन्निति अन्वाग्वन्नित्यनो आग्वन्ने इतिरेभ्यः एभ्य एतं चतुर्दशरात्रं प्रति चतुर्दशरात्रमिति चतुर्दशरात्रं प्रत्योहन् औहन्ये आदित्याः आदित्याः पृष्ठैः स्वर्गं लोकं स्वर्गमिति सुभागं लोकम् आरोहन् अरोहन् त्र्याभ्यामस्मिन् त्र्याभ्यामिति त्रियाभ्याः अस्मिन् लोके पशून् प्रति प्रत्योहन् औहन् पृष्ठैः आदित्या अमुष्मिन् लोके लोकाभ्युवन् त्र्याभ्यामस्मिन् त्र्याभ्यामिति त्रियाभ्याः अस्मिन् लोके पशवो ये एवं विद्वागुंसश्चतुर्दशरात्रमासते चतुर्दशरात्रमिति चतुर्दशरात्रं आसते उभयोरेव लोकयोः वृद्धवन्त्यस्मिन्नस्मिन्किश्च अमुष्मिन्किश्च च पृष्ठैरेव देवामुष्मिन् अमुष्मिन् लोके वृद्धवन्ति त्र्याभ्यामस्मिन् त्र्याभ्यामिति त्रियाभ्याः अस्मिन् लोके ज्योतिर्गौरायुः आयुरिति इति त्रयो भवति इति त्रियः भवतीयं ज्योतिरन्तरिक्षं गौरसौ असावायुः आयुरिमानेव लोकानभ्यारोहन्ति आरोहन्ति यदन्यतः पृष्ठानि स्युर्निविवधम् स्यान्मध्ये पृष्ठानि भवन्ति सविवधत्वायौजः सविवधत्वायेति सविवधत्वाय ओजो वै वीर्यं पृष्ठान्योजः ओज एव वीर्यं मध्यतो दधते बृहद्रथन्तराभ्यायन्ति बृहद्रथन्तराभ्यामिति इयं रथन्तरमसौ रथन्तरमिति रथन्तरम् असौ बृहदाभ्यामेव यन्त्यथो अथो इत्यथो अनयोरेव प्रतिष्ठन्ति एते वै यज्ञस्याञ्जसायनी स्तुति अञ्जसायनी इत्यञ्जसायनी स्तुतिताभ्याः स्तुति इति स्तुति ताभ्यामेव सुवर्गं लोकं सुवर्गमिति सुभागं लोकं यन्ति पराञ्चो वै एते
सुवर्गं सुवर्गं लोकं सुवर्गमिति सुभागं लोकमभ्यारोहन्ति अभ्यारोहन्ति ये अभ्यारोहन्ति इत्यभि आरोहन्ति ये प्राचीनानि प्राचीनानि पृष्ठानि पृष्ठान्युपयन्ति उपयन्ति प्रत्यङ् उपयन्ति इत्युपयन्ति प्रत्यङ् यहो भवति त्र्यः इति त्रिः भवति प्रत्यवरोढ्यै प्रत्यवरोढ्याथो प्रत्यवरोढ्या इति प्रति अवरोढ्यै अथो प्रतिष्ठित्यै अथो इत्यथो प्रतिष्ठित्या उभयोः प्रतिष्ठित्या इति प्रतिष्ठित्यै उभयोः लोकयोर्विद्ध्वा उत्तिष्ठन्ति तिष्ठन्ति चतुर्दशैताः चतुर्दशेति चतुर्दश तासां या दशाक्षरा विराट् दशाक्षरेति दश अक्षराः विराडन्नं विराटिति वीराट् अन्नं विराट् विराजिति वीराट् विराजैव विराजेति वीराजाः देवान्नाद्यम् अन्नाद्यमित्यन्नाद्यम् अवरुन्धते रुन्धते याश्चतस्रः चतस्रो दिशो दिक्षु दिष्वेव एव प्रतिष्ठन्ति अधिरात्राविद्यमीरात्रो अभितो भवतः परिगृहीत्यै परिगृहीत्यायि परिगृहीत्यै इन्द्रो वै सदृङ् देवताभिः सदृङ्गिति सदृङ् देवताभिरासीत् आसीत् सः स न व्यावृतमगच्छत् व्यावृतमिति अगच्छत् सः स प्रजापतिमिति प्रजापतिम् उपाधावत् तस्मादेतं पञ्चदशरात्रमिति पञ्चदशरात्रं प्रायच्छत् अयच्छत्तम् तेनाहिजत अयजत ततो वै सः सोऽन्याभिर्देवताभिर्व्यावृतमगच्छत् व्यावृतमिति अगच्छद्ये य एवं विद्वांसः पञ्चदशरात्रमासते पञ्चदशरात्रमिति पञ्चदशरात्रम् आसते व्यावृतमेव व्यावृतमिति आवृतम् एव पाप्मना भ्रातृव्येन गच्छन्ति ज्योतिर्गौः गौरायुः आयुरिति त्र्यः भवति त्र्यः इति त्रिः भवतीयम् वावज्यो
समिवधत्वाय
मध्यतः